केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतमस्मि सत्यमस्मि अवद्धूम अववक्तारम् अवस्तोधारम् अवदाधारम् अवदाधारम् अवालोचानमवशिष्यम् अवपुरस्तादे अवदक्षिणार्तादे अवपश्चार्तादे अवोत्तरार्तादे अवदोर्ध्वार्तादे अवातरार्तादे सर्वतोमान् पाहि पाहि शमन्तादे त्वं क्षिन्मयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्मीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वं ध्यायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारिपात् परिमितापदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं सच्चित्रयात्मः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्सुरा गणादिं पूर्वमुच्चार्य वर्णादीतदनन्तरम् अनुस्वारः परतरार्धे तुलसितं ददात् तारेण युक्तं येनत्वमनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपम् बिन्दुरुत्तररूपम् नादः सन्तानम् संहितात् सन्तिः शेषा गणेशविद्या गणः ऋषिः यजुर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं विप्राणं पाशमङ्कुशम् अभयं वरदं हस्तेन दानं पूषितध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससम् रक्तगन्धानुलेप्ताङ्गं रक्तपुष्पैः भूषितं भक्तानुकम्पिनं देवं जहत्कारुणमक्षुतम् आविर्भूतं जगद्व्याधो कृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां परः ॐ नमो प्रातपदगे ॐ नमो गणपतये ॐ नमः प्रपदपदगे ॐ नमस्ते लम्बोदराय ॐ एकदन्ताय ॐ विघ्नविनाशिने ॐ शिवसुधाय ॐ श्रीवरदमूर्तये नमो नमः एकदधर्वशिरो योधीते ब्रह्मपूजाय कल्पते स सर्वतः शुभमेतते स सर्वविघ्नैर्नवाक्ष्यते स पञ्चमहापादभूमपादः